ततः परिवृतस्ताभिरीशानो देवशक्तिभिः हन्यन्तामसुराशीघ्रम् मम प्रीत्याह चण्डिकाम् ततो देवी शरीरात्तु विनिष्क्रान्तातिभीषणा चण्डिकाशक्तिरत्युग्रा शिवा शतनिनादिनी सा चाह धूम्रजटिलमीशानमपराजिता दूतत्वम् गच्छ भगवन् पार्श्वम् शुम्भनिशुम्भयोः ब्रूहि शुम्भम् च दानवावति गर्वितौ ये चान्ये दानवास्तत्र युद्धायसमुपस्थिताः त्रैलोक्यमिन्द्रो देवाः सन्तु हविर्भुजः यूयम् पातालै यदि जीवितुमिच्छथ बलावलेपादथ चेद्भवन्तो युद्धकाङ्क्षिणः तदागच्छत तृप्यन्तु मच्छिवाः पिशितेनवः यतो नियुक्तो दौत्येन तया देव्या शिवः स्वयम् शिवदूतीति लोकेऽस्मिंस्ततः साख्यातिमागतान् तेऽपि श्रुत्वा वचो देव्या शर्वाख्यातम् महासुराः अमर्षा पूरिता जग्मुर्यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रेशरश्यचृष्टिवृष्टिबृहि ववर्षुरुद्धतामर्षास्तान् देवी मम सा च तान्प्रहितान् बाणान् शूलः